वराहमुख्यै विद्महे दण्डनाथायै धीमहि तन्नो ऋग्भिः प्रचोदयात्। वन्दे वाराहवक्त्रां वरमणिमकुटां विद्रुमश्रोत्रभूषाम् हाराग्रैवेयतुङ्गस्तनभरनमितां पीतकौशेयवस्त्राम् देवीं दक्षोर्ध्वहस्ते मुसलमथ परं लाङ्गलं वा कपालम् वामाभ्यां धारयन्तीं कुवलयकलितां श्यामलां सुप्रसन्नाम्। ऐं ग्लौं ऐं नमो भगवति वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्मुखगतिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु। ऐं ग्लौं टः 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 हुं फट् स्वाहा महावाराह्यम्बा श्रीपादुकां पूजयामि नमः।